देववातरिचिपः स्वाहाग्नि गोहृदयेनासनि गोहृदयाग्रेणपशुपतिं कृष्णं नववञ्जग्ना सर्वं मदसाभ्यमेषाणां मन्यनामहादेवमन्दः परिसभेनुग्रं देवं वनितुनावसितः शेङ्गे निवोचाभ्यां माउरल्लोहितेन विरभो गौरथेन रुद्रोर्वतेन प्रीडेन मरुतो वदेन साजन प्रमुदा भवच कण्ठगोरुद्रशान्तः पात्रं महादेवचक्रवर्त्यवनितो वसुपतेः पुरे तपबाधसमे प्रसवसमे प्रयति समे प्रसिद्धि समे भेदि समे स्वरसमे श्लोकसमे श्रवसमे श्रुतिसमे ज्योतिसमे स्वसमे दिनेन गल्पं प्राणसमे पानसमे प्यानसमे सुसमे चितन्तमाभेदन्तमे वाक्समे मनसमे चक्षुषमे समे दशसमे बलञ्चमे दिनेन गल्पन्तां मायिमावे अग्नैश्चकाभे नमः सायुधं सनियुधं चार्बुधं सन्यर्बुधं समुद्रसमध्यन्तं दशपराधसैवामे अग्नैश्चकाभे नमः संकामद्रामस्मिल्लोके विश्वदत्तसुरदत्वतो मुखो विश्वतो बाहुरुद सम्बाहुभ्यां धमति सम्पदत्रेर्द्यावा भूमि गणयन् देव एवः हरिः ॐ मारितं वातं प्रपद्ये मनुजगुः प्रप्रेषामप्राणं प्रपद्ये दशुः श्रोत्रं प्रपद्ये वागोदः मयि प्राणापानौ जनिमे ग्रन्थसुभो हृदयश्च मनसो वाग्प्रेणं बृहद्पतिर्मे ददधातु सन्नो भवतु भुवनस्य जगपतिः भूर्भुवः स्वः कयानचित्र आभुवभूते तदा मृधः सखा कया सुचितया प्रजानपासितो नभोहितो मकरन्दकः ज्ञानविदारुदेवतो अभे गुणः सखे नामविदाचरित्रे स्वतं भवातो विवेक कया स्वर्णोद्याविब्रह्मन्धसे विखन्न कया तो दीर्घ आभर बिन्दो विश्वचराजति सन्नो असुदेवदे सन्दल्वदे सन्नो जिह्वः संवरुणः सन्नो भवदर्धमः सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः भवतः सन्नः गणिकृतदेवः वर्गण्यो अविवर्गतो अहानि सम्भवन्तु नः चतुरात्रेः प्रतिधेयतां सन्न इन्द्राग्नि भवधामबोधे सन्न इन्द्रा वरुणारातहव्य सन्न इन्द्रा भूषणा वाजसातौ समिन्द्रा सोमासु विधाय संयोः देवेरविषयः वो भवन्तु वेदाय संयोरविक्रमन्तु नः सोनापतिनो भवान् दक्षराणि वे दक्षानः सर्वसप्रथाः पोहिकामयो भुवधान ऊर्जे दधातना महेरणाय तेजो वहति भतमोरसतस भाजयते हनः औषधेरिव मातरः तस्मात् अरङ्गमबोधसयाय आपूरणय दादनः द्यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः रोगदयः शान्तिः वनस्पतयः शान्तिविच्छेदेवाः शान्तिर्ब्रह्म शान्तिः सर्वगुरु शान्तिरेव शान्तिः सामा शान्तिरेधे धृते धृगोहमामित्रसमासुगासुर्वाणि भूतानि समीक्षन्ताम् सर्वाणि भूतानि समीक्षे मित्रसुगासमीक्षामहे धृते धृगोहमाध्युक्ते संस्कृतदेव्या संयुक्ते संस्कृतदेव्या संज्ञानमस्ते हरसे सोधिगे नमते अदधिगे अन्याते असतपन्तु हेतयः भावको असभगो शिवो भव नमते असविदिते नमते तनये नमते भगवन्नत जतः उपहासमे हसे ततो यतः समे हसे ततो नो अभयं कुरु सन्नः भयन्नः वसुभ्यः समित्रियानः पौघदयः सन्तु दुर्मित्रिया तस्मै सन्तु दुष्मन्धु इति सन्तपयं दिक्मः भयताम्बुरता सुक्रमचरता वसेम सरतः सदं जीवेम सरतः सदघोषणयाम सरतः सदं प्रप्रभाम सदमरीणाः श्याम सरतः सदं भूयस सरतः हरिः ॐ सुतिनः इन्द्रो वृधश्रवाः सुतिनः पूगानि स्ववेदाः सुतिनः कार्यो अर्जने सुतिनो बृहस्पतिर्दधातो पयः पृथिव्यां पयो भदे गोपयो दिव्यन्तरिक्षे पयोधाः
प्रनिशः सन्तु मजम्मा विशोरराजमचिषोः सदेशोषोः शोरकुंशो ध्रुवो ते भैरवमसि अग्निदेवता बाधो देवता सूरजो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता दिजा देवता मरुतो देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वर्गो देवता ओम सत्यो जातं प्रवदयामि ततो जाता वै नमो नमः भवे भवे नादि भवे भवत्समां भवत भवाय नमः वामदेवाय नमो दिष्टाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कविगणाय नमो बलाय नमो बलप्रवदनाय नमः सर्वभूतभवनाय नमो ब्रह्मणाय नमः अघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वतर्केभ्यो नमस्ते श्रीरूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानात्र विद्यानां ईश्वरात्र भूतानां ब्रह्मा देवते ब्रह्मणो धीमहि ब्रह्मा शिवो मे सदा शिवो नाम चित्तदेवितानादयातमाहि गोचेहि दिवदयाम्यायुर्वेणा नाहराय पूर्वाय तुलदाय तुवेज्याय अवसानि देव सर्वधर्मरितानि परासवासितधन्मन्मासवाजो जाम्ने वेदान्ते यावहादान्यो भदयः जाम्ने वनमदयः जाम्ने देवाः जाम्ने धर्मगोजान्ति सामा शान्तिरेधे सर्वे खम्महे खवेदाना गौरसो जत्सामा सर्वे कामे वैनमेतद्वेदाना गुरसेना विघ्नदे हरि ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः ॐ शान्तिः ॐ शान्तिः सुशान्तिर्भवतु तो गुरु प्रसाद को पूछोगे मला उत्तर दिला त्या कैसे आज नाम क्या करना मैं सन्यास